वै वै सर्वेभ्यः सर्वेभ्यो कामेभ्यः कामेभ्यो वै सर्वेभ्यः सर्वेभ्यो वै कामेभ्यः वै कामेभ्यः कामेभ्यो वै वै कामेभ्यः सन्धः सन्धः कामेभ्यो वै वै कामेभ्यः सन्धः कामेभ्यः सन्धः सन्धः कामेभ्यः कामेभ्यः सन्धः दुहे दुहे सन्धः कामेभ्यः कामेभ्यः सन्धः दुहे सन्धः दुहे दुहे सन्धः सन्धः दुहे दुहे सन्धः सन्धः दुहे ददे सन्धः सन्धः तद्दुहे दुहे तद्दुहे यजमाना यजमाना तद्दुहे दुहे तद्यजमानाः तद्यजमाना यजमाना तद्यजमाना सर्वान् सर्वान् यजमाना तद्यजमाना सर्वान्